कोऽपि पञ्चकं स्तोत्रं वेदान्तवाक्येषु सदा रमन्तो वीक्षाणमात्रेण च तोष्यन्तो अशोकवन्तः करुणेकवन्तः कोपिनवन्तः खलु भाग्यवन्तः मूलं तरो केवलमाश्रयन्तः पाणिद्वये भोक्तुमात्रयन्तः कन्तामपि श्रीमिव पूजयन्तः कोपिनवन्तः खलु भाग्यवन्तः देहाभिमानं परिहृत्य दूरात् आत्मानमात्मन्यवलोकयन्तः अहर्निशं ब्रह्मण्ये रमन्तः कोपिनवन्तः खलु भाग्यवन्तः स्वानन्दभावे परितुष्टिमन्तः स्वस्वान्तः सर्वेन्द्रियवृत्तिमन्तः नान्दन्नमद्यन्न बहिस्मरन्तः कोपिनवन्तः खलु भाग्यवन्तः पञ्चाक्षरं पावनमुच्चरन्तः पतिं पशूनां हृदि भावयन्तः वीक्षासनानीक्षु परिभ्रमन्तः कोपिनवन्तः खलु भाग्यवन्तः इति श्रीमद् शङ्कराचार्य विरचितं कोपिन पञ्चकं स्तोत्रं सम्पूर्णम्।